వెల్కమ్ టు ఈ పాఠశాల ఈ పీ కృతే పాఠశాల కృతే స్వాగతం వ్యాహరామి అహం శ్రీపాదసుబ్రహ్మణ్య హైదరాబాద్ నగరాత్ ఆగతవాహం హైదరాబాద్ నగర పొట్టి శ్రీరాములుగువిద్యాల సంస్కృత ఆచార్య అహమస్ సమాసే विभाषा जसि इति सूत्रद्वयम अधिकृत्य मया अध्याप्यते भवतां सौकर्याय अस्मिन् पाठे ये मुख्याह अंशाः वर्तन्ते तां अधिकृत्य संग्रहेण वदामि प्रथमतः उपोद्घातः माया उच्यते तृतीया समासे इति सूत्रस्य अर्थः वर्ण्यते अस्मिन् तृतीयसमासे इति सूत्रे समासग्रहणे अनुवर्तमाने पुनः समासग्रहणस्य प्रयोजनं वर्ण्यते तादर्थात् ताच्छब्द्यम् इति भाष्यवचनस्य अर्थः तृतीयासमासार्थानि పదాని తృతీయ సమాసీ ఉద్యత అాదర్థ్యం లౌకిక వాక్యగత మాసేన పూర్వాయ దేహీతి భాష్యోదాహమే తమాణం అథవా ఏతత్ ప్రయోజనం యోగాంగం యథా ఉపజాయేత సతిచ యోగాంగే योगविभागः करिष्यते तृतीया असमासे इति तत्र योगविभागेन सम्पन्ने तृतीया इति प्रथमसूत्रे एवम् अर्थः भवति तृतीया समासरूपाणि

मासेन पूर्वाय देहि इत्युदाहरणम् अन्ततः विभाषा जसि इति सूत्रस्य अर्थः वर्ण्यते उदाहरणं दीयते जसि इत्यस्य प्रयोजनमपि उच्यते इदानीम् अस्य पाठस्य उपोद्घातः मया उच्यते तृतीया समासे इति एकपदं सूत्रम् इदम् నహువ్యూహౌతి సూత్రత్ నార్తెతే సర్వాదీ సర్వమానిత సర్వపదనువర్త్యంతతృతీయసమాసంజ్ఞవతీతి సూత్ర అర్థ మాసపూర్వాహీత మాసే పూర్వ మాసపూర్వీ అయం తృతీయ समासः अतः मासपूर्वशब्दस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञायां प्राप्तायाम् अनेन तृतीया समासे इति सूत्रेण तन्निषेधे सर्वनामसंज्ञाप्रयुक्त ಸ್ನೈ ಆದೇಶ್ ಪ್ರತ್ಯೇ ಮಾಸಪೂರ್ವಾಪತಿ ಮಾಸಪೂರ್ವಸ್ಮೈತಿ ವಿಭಾಷಾ ದಿಕ್ಸೆ ಬಹು ರಿಹೌ ಇ ಸೂತ್ರ ಸ್ರಹಣೆ ಇತಿ ಸಸೆ ಸೂತ್ರ ಸ್ರಹಣ ಕಂ ಪ್ರಯೋಜನ ಉಚ್ಯತೆ తాదర్ధ్యাৎ తాచ్ఛద్యం అర్థాత్ తృతీయ సమాసార్థాని పదాని తృతీయ సమాసః इति అత్ర తాదర్ధ్యం కుత్రవర్తతే హిచుక్తు లౌకిక వాక్యగతం इदं తాదర్ధ్యం ఇచ్ఛక్తం

අනේන සූත්‍රේන උත්්‍යදේ. අතයේවා මාසේන පෝරවස්මයි ඉදි ලෝකිිකවාකයන් නාස්ති මාසේන පෝරවායා ඉතියව ලෝකිකවා්‍යම් අයුබෝහෝ අයම් විශේෂ හා පවද්ධෙහි ඥාත වයහා. අස්මාපිහි නබහුවරීහෝ විති සූත්‍රම්

ಲಕಿವಾಕ್ಯಗತ್ಯೆ ಅಲೌಕಿವಾಕ್ಯಗತ ಸೇವ ವಿಶೇಷ ಕಥಮಯರ್ಥಿ ತಂಶನ ಅಧ್ಯಾಪನಕಾಲೇ ಮಶ್ಯಂ ಉಚ್ಯತೆ ಅಥವಾ ಸ್ರಹಣಸ್ರಯೋಜನ ಯೋಗಾಂಗ್ ಯಥ ಉಪಜಾತ ಭಾಷ್ಯ ಸತಿಚಾಂಗೇ ಯೋಗ ವಿಭಾಗ ಕರಿಷ್ಯತೆ

न भवन्तीत्यर्थः मासपूर्वाय देहि इत्युदाहरणम् असमासे इति द्वितीयं सूत्रम् तत्र पर्युदासात् समासभिन्नं समाससदृशञ्च लौकिकवाक्यं स्वीक्रियते प्रथमतः सूत्रस्य अयमर्थः

अस्मेन पाठे विभाषा जस इति सूत्रस्य अर्थः विव्रियते जसाधारं यत् शीभावाख्यं कार्यं तत्र द्वन्द्वे विकल्पेना सर्वनामसौन्या भवति इति सूत्रस्य अर्थः कथमयमर्थः लब्धः इति अंशः तस्य अंशस्य పఠనకాళే మయా వివ్రీయతే ఇం వర్ణాశ్రమేతరే వర్ణాశ్రమేతర కాపద్వయం వర్ణాశ ఆశ్రమా ఇతర వర్ణాశ్రమేతర శబ్దా జస్ర జస్ ప్రత్యే అనెం సూత్రే సర్వసంజా

ಸರ್ವಸಂಯಕೋ ನೋತಿ ಸೂತ್ರ ಅರ್ಥ ಅ ತೃತೀಯಸುಕ್ವಸದೃಶ್ನಾಥಕಲಹನಿಪುಣಮಿಶ್ರಸ್ಲಕ್ಷಣೈ ಸೂತ್ರ ವಿಹ ಯೋಕ್ ತೃತೀಯ ಸಹ ಗೃಹ್ಯತೆ ಮಾಸಪೂರ್ವಾ ದೇಹಿ ಸಂವತ್ಸರಪೂರ್ವಾ ದೇಹಿ उदाहरणं मासेन पूर्वः मासपूर्वः पूर्वसदृशे इत्यादिसूत्रेण तृतीया तत्पुरुषः तत्र कृतः मासपूर्वशब्दात् चतुर्थी एकवचने ङे प्रत्यये मासपूर्वा ञे इति स्थिते अयं सर्वाद्यन्ततृतीयासमासः भवति इति कृत्वा अनेन सूत्रेण सर्वनामसंज्ञानिषेधे

සරනාම සංයාා ප්‍රාත්ථායිති භාවයන්තු ඒෝ මේ සංවස්සර පෝර්වාය දේශීත්‍ය පෙවදාහරනම් සංවස්සරන පෝර්හා සංවස්සර පෝරවාහා තස්මයි සංවස්සර පෝරවායා ඉති සංවස්සර පෝර්ව ශබ්ධාති ඒ ප්‍රතියේයේ අතරාපි පෝර්වසදුෘු ශේතතියාදි සූත්‍රේන තෘතියා තත්පුරුෂ සමාසයේ සංවස්සර පූර්වා ඉදිරෝපම් පවති සංවස්සර පූර්ව ශබ්ධාත් ගේ ප්‍රතියයේ සර්වාදීනි සර්වනාමානී ඉති සූත්‍රේණ, නිත්‍යම් සරවනාම සෝංයා ප්‍රාප්තා පරන්තු, තෘතියා සමාසයේ ඉති සූත්‍රේණ ස නිශිද්ධායිත කරොත්පා, සර්වනාම සෝඥයායා හා භාවාත, සරනාමනස්ම යිීති සූත්‍රේණ ස්මයාදේශ හා නභවත. කින්තු රාමායායිතුවතු संवत्सरपूर्वाय इति रूपं भवति अत्र विभाषा दिक्समासे बहुव्रीहो इति सूत्रात् समासग्रहणे अनुवर्तमाने पुनः समासग्रहणं किमर्थं सूत्रे कृतम् इति प्रश्नः अस्ति पुनः उपात्तस्य समासग्रहणस्य इदं प्रयोजनम् अयं समासः प्राथमकल्पिकः यस्मिन् ऐकपद्यम् ऐकस्वर्यम् एकविभक्तित्वञ्च इति अस्ति तादर्थ्यात् ताच्छब्ं तृतीयासमासार्थानि पदानि तृतीयसमासः इति यत् तादर्थ्यात् ताच्छब्ं तस्येदं ग्रहणं भवति एतादृश अर्धलाभायैव पुनः सूत्रे समासग्रहणं कृतमिति भवद्भिः भावनीयम् अस्ति तादर्थ्यात् ताच्छब्दमिति किल इतः प्राक् मया उक्तम् इदं वाक्यम् एकं वारं न बहुव्रीहौ इति पाठ अध्यापनकाले आगतमिति भवद्भिः अवश्यं स्मर्तव्यम् इदानीं

अहम स्मरायामि न होइति सूत्र अध्यापन काले तादरध्यात् ताच्छद्यम इचुकत्वा बहुरीह यर्धानि पदानि बहुरीहि इह उक्तम तादरध्यम कुत्र वर्तते बहुरीह ලෝකික විග්‍රහවා කියයේ තාගරදියුම් නාස්ති තස්ය ලෝකික විග්‍රහවා කිය සිය ප්‍රථගයව ප්‍රයෝගාත් අතහා ලෝකික විග්‍රහවා කියේ සර්වනාම සෝුන්යා ප්‍රතිශයදහා නාස්ති ලෝකක විග්‍රහයේ සරණාම සවන්යා ප්‍රවර්ථත ඒවා අතව තතර ලෝකික විග්‍රහවාකමු එයව මුක්ත මස්මා පිහි

ಅಸ್ಮದು ಪಿತೃಸು ಇಲೌಕಿಕವಿಗ್ರಹವಾಕ್ಯೆ ಸರ್ವ ಸಂಪ್ರತಿಷೇಧ ತರ್ವ ಸಂಜಾ ಪ್ರಯುಕ್ತ ಅಕಚ್ ಪ್ರತ್ಯಯ ನ ಪ್ರವರ್ತತೆ ಕ ಪ್ರತ್ಯ ಸತ್ಯ ಅಲೌಕಿಕವಿಗ್ರಹವಾಕ್ಯೆ ಕೃತ ಸೇಯತೆ ತ್ವತ್ಕೃಕ ಮತ್ಕೃಕ್ರತ್ಯಯ ಕ್ರಿ ತೀಮ್ త్వత్ పితృక మకత్పితృక శ్రూత ఏం నహువ్రీయు సూత్రే తాదర్థ్యా తాచ్ఛబ్దమి తాదర్థ్యం అలౌకిక విగ్రహవాక్యగతం ఇది ఏకం వారం భవంత భోవే స్మరంతు సూత్రే తృతీయ సమాసే సూత్రే తాదర్థ్యా తాదర్థ్యాచ్ఛబ్దమి ఏవం

अत्र तृतीयसमासे इति सूत्रस्य अर्धवर्णनसन्दर्भे तादर्थ्यं लौकिकवाक्यगतम् इति उक्तं किल कथम् इति एकं वारम् अस्माभिः परिशीलनीयं लौकिकवाक्ये च तादर्थ्यं लोकदृष्ट्या उक्तम् इति भावनीयं तत्र प्रदीपव्याख्यां उद्योत व्याख्यान जाए तो परिचेलयामा तरही अयम अर्थविशेषा यहाँ तो लोकदृष्टिया तादर्ध्यम् लोकेकवाक्यगतम इति भाष्ये गुप्तम इति अस्माभिहि भावनियोऽत्र उद्योते केमुक्तम् लोको लोको हि तस्मादेवलोकेकवाक्यात ताम् वृत्तिम् निष्पन्नाम मन्यते इति तत्र उक्तम् अतः भाष्यानुपपत्तिः नास्ति अन्यथा लौकिकविग्रहवाक्यस्य पृथगैव प्रयोगात् समासतादर्थ्याभावात् लौकिकवाक्यगतं तादर्थ्यमिति भाष्योक्तिः अनुपपन्ना स्यात् एवञ्च मासेन पूर्वाय देहीति भाष्य भाष्य उदाहरणदर्शनेन अयं निषेधः लौकिकवाक्ये इति ज्ञायते भवतु लौकिकवाक्ये अयं निषेधः भवेत् मासेन पूर्वाय

सर्वनामसंज्ञायाः प्रतिषेधः द्वितीय तृतीय समासे इति सूत्रेण मासपूर्वायाय इति मुख्ये समासे निषेधः इति अस्माभिः ज्ञातव्यम् लौकिकवाक्ये अयम् सर्वनामसंज्ञा निषेधः इति विषयस्य उपपादानार्थं महाभाष्ये अथवा ఇత్యాదిన కించిత్ సమాధానాంతరం ఉక్తం చిత్ ఉపపాద్యతే అస్మిన్ తృతీయ సమాసే సూత్రే విభాషాదిక్సమాసే బహువీహతి సూత్రదే సమాసగ్రహణే అనువర్తమాని పునః సమాసగ్రహణం వ్యర్థం సత్ జ్ఞాపయతి योगाङ्गं यथा उपजायेता इति योगरूपम् अङ्गम् अष्टाध्याय्याः इत्यर्थः सति च योगाङ्गे योगविभागः करिष्यते तृतीया असमासे इति तृतीया इत्यत्र सम्बन्धसामान्यार्थकषष्ठ्याः

ತೃತೀಯ ಸಸ್ಯ ಲೌಕಿಕವಾಕ್ಯೆ ಸರ್ವ ಸಂಷೇಧ ಸಿದ್ಧ ಅಸ್ಮ್ಯ ಇಂ ತೃತೀಯ ಸಾಮೇ ಇಭಾಗುಕ್ತ ತೃತೀಯ ಪ್ರಥಮ ಸೂತ್ರ ಸೂತ್ರವಾತ್ ಷ್ಯಾ ಅಸ್ಮರು ಸೇರಿ ಪದಮರ್ತದೆ ತೃತೀಯ ಸಸೆ ಇರ್ಥ ಸರ್ವಪದ ಅನುವರ್ತತೆ ನವರ್ತದೆ ತೃತೀಯ ಸೂ ಸರ್ವಾ ಸೂತ್ರ ಅರ್ಥ ಫಲಿತ ಮಾಸಪೂರ್ವಾ ದೇಹಿ ಸಂವತ್ಸರಪೂರ್ವಾಯ ದೇಹಿರಣ

सर्वनाम सौख्या निषेधात् सर्वनाम न स्मय सूत्रेण स्मयादेशः न भवति मासपूर्वाया संवसरपूर्वाया इति रूपे भवतः असमासे इति द्वितीयं सूत्रम् असमासे इति परयुदासः न समासे असमासे इति समासभिन्नी समास सदृषे चैत अर्थः సమాసభిం సమాసదృశిక విగ్రహవాక్యం అనువర్తతే అది ప్రథమసూత్రం అనువర్తృతీయా సూత్రత్ ష్యాక్తం కిల సంబంధసామాన సహా శబ్ద ఏవంచ సంబంధ సామానర్థ అక్క పంచమ్యర్థ స్వీక్రీయతే తృతీయా సర్వాదీని సర్వసౌమ్యాన్ని నవంతీతి సూత్ర ఫలిత మాసేన పూర్వాయ దేహీతాహరణం లౌకిక వాక్యే असमासे इति द्वितीयसूत्रेण सर्वनामसंज्ञानिषेधात् पूर्वाया इत्येव भवति पूर्वस्मै इति न भवति विभाषाजसि इति द्वितीयं सूत्रम् इदानीं मया अध्याप्यते विभाषा जसि इति पदच्छेदः सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामपदम् अनुवर्तते

जसि शब्दः सूत्रे जसि लुप्त पदं लुप्त लुप्तद्वितीयान्तं वा वक्तव्यं यतः सूत्रस्य अर्थवर्णनवेलायां जसि इति पदं स्वीकृत्य सप्तम्यर्थो वा द्वितीयार्थो वा वर्ण्यते जसः इ इत्यत्र इकारेण ಗ್ರಹಣ ಯಾ ಅನೇನ ಸೂತ್ರೇಣ ಸರ್ವನಾಮ ಇಕಾರ ವಿಕಲ್ಪಸ ಸಂಧೀಯತೆ ಖಿಲ ಇಕಾರ್ಯ ಕೂತ್ರಪ್ಯಭಾವತ್ ಅಕಾರಪದ ಇಕಾರಿಯ ಗ್ರಹಣಸ್ತಿ ಐಕಾರ ಗ್ರಹಣ

कार्ये कर्तव्ये इति अत एव सिद्धांत कौमुद्यां जसः अथवा जसाधारण यत् श्री भावाख्यं कार्यं इचोक्तम् अत्र जसः इहि जसिहि उक्तत्वात् जसः यत् ईकारात्मकं कार्यं

परन्तु अकच्प्रत्ययः न भवति इति भवद्भिः ज्ञातव्यम् एवञ्च सिद्धान्तकौमुद्यां विभाषाजसी इति सूत्रस्य अयमर्थः एवं वर्णितः जसाधारं यत् शीभावाख्यं कार्यं तत्र कर्तव्ये द्वन्द्वे सर्वनामसंज्ञा वा इति वर्णाश्च ಆಶ್ರಮ್ಚ ಇತರೆ ಲೌಕಿಕವಿಗ್ರಹೇ ಇತರೇತರ ಯೋಗ ವ್ವಂದ್ ವರ್ಣಶ್ರಮತರ ಶಷ್ಪ ತಸ್ಮ್ ಜಸ್ತ್ರಮತರ ಜಸ್ತಿ ಸ್ಥಿತಿ ತೀತರ ಶಕ తిర్వాదీని సర్వనామాని సూత్రేణ తత్ర తర్వనామ సంజ్ఞాన ప్రవర్త క్వేచ నిషేధాత్ ఇం వర్ణాశ్రమేతరబ్దా జస్ ప్రత్యే అనెం విభాషా జసీతి సూత్రేణ జసాధార ශ්‍රීභාවාෂයේ කාරියේ කර්තවයේ විකල්පයන සරනාම සෝංඥායාම් සර්වනාම සෝං්‍යා සද්භාවේ ජස ශීතිසූත්‍රයන ශ්‍රාදේශයේ, වර්නාාශ්‍රමය තරා ඊ ඉතිජාතයේ ආත්ගුණ හා යිතිසූත්‍රයන ගුණේ වර්නාාශ්‍රමේතරේ ඉතිරූපම පවති සරවනාම සෝංඥායා හා භාව පක්ෂයේ जसस्सी इति सूत्रेण श्रीआदेशः न भवति किन्तु वर्णाश्रमेतराः इत्येव रूपं भवति तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रेण दीर्घे वर्णाश्रमेतराः इति सर्वनामसंज्ञायां श्रीआदेशः भवति सर्वनामसंज्ञायाः अभावे श्री आदेशः නභවති. ඉදානීම් කිමුක්තොම් ජසහා ඉහි ජසිහි ඉති ව්‍යඥ්‍යානන ශීභාවම් ප්‍රතිේව සරනාාම සං්‍යයායිච්චක්තම්. කොතහා වර්නාාශ්‍රමය තර ශබද්දස්ය සරුණාම සං්‍යායාම් सर्वनामसंज्ञाप्रयुक्तं कार्यं श्रीभावः भवेत् अथवा अव्यय सर्वनाम्नाम् अकच्प्राक्टेः इति सूत्रेण अकच्प्रत्ययो वा भवेत् परन्तु अनेन सूत्रेण जसः श्रीभावे कर्तव्ये एव विकल्पेन सर्वनामसंज्ञा भवति इत्युक्तत्वात् अत्र सर्वनाम भवति शीआदेशकच् प्रत्ययस्तु भवति अतः अकच् कुतः अभाव कर्नाम संज्ञा प्रयुक्तकार्यं अक्रत्यय परंतु विषये शीषे सर्वनाम संज्ञा प्रवर्तते है्युक्त अकज् विषये सर्वनाम संज्ञाया अभा प्रत्यय ಅನ್ನ ಪ್ರವರ್ತು ಸ್ವಾ ಕ ಪ್ರತ್ಯತಿ ಅಥವಾ ಅಜ್ಞಾತಿಯರ್ಥೆ ಕ ಪ್ರತ್ಯತಿ ವರ್ಣಾಶ್ರತರ ಊಪ ಅಶ್ನ ವರ್ತದೆ ಅಯುಭೋ ವರ್ಣಾಶ್ರಮತರ ಶಕಚ್ ಪ್ರತ್ಯ ವರ್ಣಾಶ್ರಮತರ ಫಂತಿ ಯಾತ ಅವರ್ಮ ಅಕಚ್ ಪ್ರಕ್ಟೇ ಇ ಸೂತ್ರೇಣ

यदि कप्रत्ययः स्यात् तर्हि वर्णाश्रमेतरशब्द अनन्तरं कप्रत्ययो जातः इदानीं वर्णाश्रमेतरशब्दस्य जस्प्रत्ययस्य च मध्ये कप्रत्ययः अस्ति एवञ्च कप्रत्ययेन व्यवधानात् विभाषा जसीति सूत्रेण द्वन्द्वसमासात् अव्यवहितपरः जस्प्रत्ययः नास्ति इति कृत्वा तत्र कप्रत्ययेन व्यवधानात् जशस्सी इति सूत्रेण श्रीभावः न प्रवर्तते कुतः अनेन सूत्रेण सर्वनामसंज्ञायाः अप्रवृत्तेः अयि भोः अनेन सूत्रेण वैकल्पिकसर्वनामसंज्ञा मास्तु

अप्रात्ये हेतु वर्णाश्रमेतरा काहि इति एकस्यैव इष्टस्य रूपस्य सिद्धि अतः एतत् सिद्ध्यर्थं अकच प्रत्यय वार्णार्थं कुत्र वर्णाश्रमेतरा जस्यति अवस्थायाम् अकच प्रत्यय वार्णार्थं विभाषाजसीति सूत्रे जसः हि जसि हि